एतमक्षरम् अनिर्देशम् अव्यक्तं पर्युपास्यते सर्वत्रागमचिन्तं च कूटस्थम् अचलं ध्रुवम् सौम्यमिन्द्रियग्रामं सर्वत्र समबुद्धय हे पप्रवन्ति मामेव सर्वभूतो हिते रता क्लेशदीकतरस्ते स्वम् अव्यक्तायाशक्तचेतसम् अव्यक्त्वा हि गतिर्दुःखम् बृहद्वाप्तिर्वाप्यते एतु सर्वाणि कर्माणि मयि संन्यस्य मत्परः अननेनेवो युगेन मां ध्यायन्तो युपास्यते तेषाम् अहं समुद्धर्त्वा मृत्यु संसारसागरात् भवामि न चिरत्पार्थ मज्जावेशितचेतसाम् मज्जेव मन आदस्य मयि बुद्धिं निवेशय निवशिष्यसि मज्जेव अत ऊर्ध्वं न संशय अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयुगेन तत मामैच्छाप्तुं धनञ्जय अभ्यासमर्थायसि मत्कर्म परमः भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदभ्यासक्तायसि कर्तुं मदैगमाश्रित सर्वकर्म फलत्यागं तत् कुरु यतयात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् विशिष्यते ध्यानात् कर्म फलत्यागात् शान्तिरन्तरम् अत्यष्ट्वा सर्वभूतानां मैत्र करुण एव च निर्मम निरहङ्कार समाधुक सुखंस्कमि सन्तुष्ट सततं योगी यतयात्मादिरनिश्चय मज्जर्पित मनो बुद्धिर्युमदभक्त समे प्रिय यस्मन्नुद्धिजते लोकान्नुद्धिजते च यः हर्षं हर्षयुद्वेगै मुक्तया स च मे प्रिय अनपेक्ष शुचिर्दक्ष उदासीनगतवेतः सर्वारम्भ परित्यागी युमदभक्त स्वमे प्रिय यो न रिष्यति न दृष्टि न शुचन्ति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्ये प्रिय नर समशत्रु च मित्रे च तथा मानापमानयो शीतोष्ण सुखदुःखेषु समसङ्गविवर्जित तुल्यनिन्दास्तुतिर्मौनी सन्तुष्ट येन केनचित् अनिकेत स्थिरमतिर्भक्तिमान् मे प्रिय नर एतु धर्ममृतम् इदं यातु उक्तं पर्युपास्यते सद्धदानामत्परमा भक्तास्ते अतीव मे प्रिय इति श्रीमहाभारते शतसहस्रं संहितायां वैयासिकं भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां श्रीकृष्ण अर्जुन संवादे भक्तियोगो नामकं 12 अध्याय।